श्रीमद्भागवत महापुराणं तृतीयस्कन्धः अथ चतुर्थोऽध्यायः நான்காவது அத்தியாயம் உத்தவரிடம் விடைபெற்ற விதுரர் மைத்ரேய மகரிஷியை சந்தித்தல். உத்தவ உவாச்ச அத தே ததனுஜ்ஞாதா புக்த்வா பீத்வா ச வாருணி தயா விப்ரம்ஷிதஞானா துருக்தைர்மர்மபஸ்பృశுः தேஷாமைரேய தோஷேன விஷமீக்ருதசேதசாம் निम्लोचतिरवासीद्वेनूनामिव मर्दनम् भगवान् स्वात्ममायायाः गतिं तामवलोक्य सः सरस्वतीम् उपस्पृश्य वृक्षमूलम् उपाविशत्. अहं चोक्तो भगवता प्रपन्नार्तिहरेणः बदरीं त्वं प्रयाहीति स्वकुलं संजिगीर्षुना. अथापि तदभिप्रेतं जानन् अहम् अरिन्दम पृष्ठतोऽन्वगमं भर्तुः पादविश्लेषणाक्षमः अद्राक्षमेकमासीनं विचिन्वन् दयितं पतिं श्रीनिकेतं सरस्वत्यां कृतकेतमकेतनं श्यामावदातं विरजं प्रशान्तारुणलोचनं दोभिश्चतुर्भिर्विदितं पीतकौशाम्भरेण च वामौरौ अधिश्रित्य दक्षिणाङ्घ्रिसरोरुहम् अपाश्रितार्भगाश्वत्थम् अकृशं त्यक्तपिप्पलं तस्मिन् महाभागवतो वैपायनसुहृत्सखा लोकाननुचरन् सिद्ध आससादयदृच्छया. तस्यानुरक्तस्य मुनेर्मुकुन्दः प्रमोदभावानतकन्दरस्य आशृण्वतो मामनुरागहास समीक्षया विश्रमयन्नुवाच. श्रीभगवानुवाच वेदाहमन्तर्मनसीप्सितं ते ददामि यत्तद्दुरवापमन्यैः सत्रे पुरा विश्वसृजां वसूनां मत्सिद्धिकामेन वसो त्वयेष्टः स एष साधोचरमो भवानाम् आसादितस्ते मदनुग्रहो यत् यन्मां नृलोकान् रह उत्सृजन्तं दिष्ट्या ददृश्वान् विशदानुवृत्त्या. पुरा मया प्रोक्तमजायनाभ्ये पद्मे निषन्नाय ममादिसर्गे ज्ञानं परं मन्महिमावभासं यत्सूरयो भागवतं वदन्ति. इत्यादृतोक्तः परमस्य पुंसः प्रतिक्षिणानुग्रहभाजनोऽहं स्नेहोत्तरो मास्खलिताक्षरस्तं मुञ्चन्षु च प्राञ्जलिराभभाषे. कोन्वीशते पादसरोजभाजां सुदुर्लभोर्तेषु चतुष्वपीह तथापि नाहं प्रवृणोमि भूमन् भवत्पदाम्भोजनिषेवनोत्सुकः. कर्माण्यनीहस्य भवो भवस्य ते दुर्गाश्रयोऽथारिभयात् पलायनं कालात्मनो यत्प्रमदायुताश्रयः स्वात्मन्रते खिद्यति धीर्विदामिह. मन्त्रेषु मां वा उपहूय यत्त्वं
अकुण्ठिताखण्डसदात्मबोधः पृच्छेः प्रभो मुक्त इवाप्रमत्तस्तन्नो मनो मोहयतीव देव ज्ञानं परं स्वात्मरः प्रकाशं प्रोवाच कस्मै भगवान् समग्रम् अपि क्षमं नो ग्रहणाय भर्तर्वदाञ्जसा यद्वृजिनं तरेम इत्यावेदितहार्दाय मह्यं स भगवान् परः आदिदेशारविन्दाक्ष आत्मनः परमां स्थितिं स एवमाराधितपादतीर्थात् अधीततत्त्वात्मविबोधमार्गः प्रणम्य पादौ परिवृत्य देवम् इहागतोऽहं विरहातुरात्मा सोऽहं तद्दर्शनाह्लादवियोगार्तियुतः प्रभो गमिष्ये दयितं तस्य बदर्याश्रममण्डलं यत्र नारायणो देवो नरश्च भगवान् ऋषिः मृदुतीव्रं तपो दीर्घं ते पाते लोकभावनौ श्रीशुक उवाच इत्युद्धवात् उपाकर्ण्य सुहृदां दुस्सहं वधं ज्ञानेन अशमयत् क्षत्ता शोकम् उत्पतितं बुधः सतं महाभागवतं व्रजन्तं कौरवर्षभः विश्रम्भाद् अभ्यदत्तेदं मुख्यं कृष्णपरिग्रहे विदुर उवाच ज्ञानं परं स्वात्मरः प्रकाशं यदाह योगेश्वरैश्वरस्ते वक्तुं भवानोर्हति यद्धि विष्णोर्भृत्या स्वभृत्यार्थकृतश्चरन्ति उद्धव उवाच ननु ते तत्स्वसम्राध्य ऋषिः कौशार ओन्दिमे साक्षाद्भगवता दिष्टो मर्त्यलोकं जिहासता श्रीशुक उवाच इति सह विदुरेण विश्वमूर्ते गुणकथया सुदया प्लावितोरुतापः क्षणमिव पुलिनेयमस्वसुस्तां समुषित औभगविर्निशां ततोगात् राजोवाच निधनम् उपगतेषु वृष्णिभोजेषु अधिरतयूथपयूथपेषु मुख्यः स तु कथम् अवशिष्ट उद्धवो यत् हरिरपि तद्यज आकृतिं त्रयधीशः श्रीशुक उवाच ब्रह्मशापापदेशेन कालेनामोघवाञ्छितः संहृत्य स्वकुलं नूनं त्यक्ष्यन् देहमचिन्तयत् तस्मान् लोकादुपरते मयि ज्ञानं मदाश्रयम् अर्हत्युद्धव एवाधा सम्प्रत्यात्मवतां वरः नोद्धवोऽन्वपि मन्यूनो यद्गुणैर्नार्दितः प्रभुः अतो मद्वयुनं लोकं प्राहयन्निह तिष्ठतो एवं त्रिलोकगुरुणा सन्दिष्टः शब्दयोनिना बदर्याश्रममासाद्य हरिमीजे समाधिना विदुरोऽप्युद्धवा श्रुत्वा कृष्णस्य परमात्मनः क्रीडयोपातदेहस्य कर्माणि श्लाघितानि च देहन्यासं च तस्यैवं धीराणां धैर्यवर्धनम् अन्येषां दुष्करतरं
पशूनां विक्लवात्मनाम् आत्मानं च कुरु श्रेष्ठ कृष्णेन मनसेक्षितं ध्यायन् गते भागवते रुरोधप्रेमविह्वलः कालिन्द्याः सिद्ध अहोभिर्भरतर्षभः प्रापद्यत स्वसरितं यत्र मित्रासुतो मुनिः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे विदुरोद्धवसंवादे चतुर्थोऽध्यायः। हरे नमः हरे नमः हरे नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द।